इत्येव अज्ञानार्थक इत्यर्थः यदा उपदेशु अज्ञानार्थात् विशेष धातुः कञ्च्या क्विन् सर्वनाम्नः सर्वनामाकारन्तदेशस्य दुष्वर्षु कुत्व सचित्वा प्रश्चेति शः तस्य जत्वेन कः तस्य कुत्वेन कः तस्य जत्वेन पक्षे कः तादृक् चेदं सम्पन्नम् अत्र प्रक्रिया मध्ये अस्ति सूत्रार्थः सामान्यतया उक्तः यदादिषु उपदेशु अज्ञानार्थात् विशेष धातोः अनालोचने इत्यनेन अज्ञानार्थ धातुः स्वीकृतः अज्ञानार्थ धातुः नाम आलोचनं नाम चक्षुसाधनं ज्ञानम् इति स्वीकृत्य अनालोचनं नाम ज्ञानसामान्यम् इति स्वीकृतः केवलं चक्षुसाधनं ज्ञानम् इत्येव न ज्ञानसामान्यम् अपि प्रसिद्ध्यते इति पतञ्जलिना तथा दृष्टम् ज्ञानसामान्य प्रतिषेधं स्वीकृत्य एव अत्रापि कौमुदी अर्थः उक्तः यदादिषु उपपदेषु अज्ञानार्थात् विशेष धातोः नाम यत्र दिशधातोः ज्ञानमित्यर्थः नास्ति केवलं चक्षुसम्बन्धी चक्षुस्साधनीभूतज्ञानमिति न सामान्य सर्वं ज्ञानं मात्र स्वीकृतं ज्ञानमित्यर्थः यदा नास्ति तदा यदादिषु उपपदेषु दिशधातोः कन् प्रत्ययः भवति च क्विन् इति सूत्रार्थः प्रक्रिया पूर्वपक्षायां चुष्टाय कृत्वा इदानीं तत्र न गतम् इदानीम् अत्र आगमनवर्गं दृश्यते यदादिषु चकारात् स्पृशोऽन्तके क्विन् इति इत्यतः क्विन् अनुकृष्यते भवतु आलोचनः ज्ञानसामान्यं निरीक्षितं तदेव सर्वं ज्ञानसामान्यम् अत्र आलोचनं तद्भिन्नम् अनालोचनं तदाह यदादिषु इत्यादिना अनालोचने तं पश्यति तद्दर्शः कर्मण्यः एवञ्च अत्र तं पश्यति तद्दर्शः इत्यत्र चक्षुसाधनीभूतं ज्ञानमत्र अस्ति इति कृत्वा अत्र कण् नास्ति अन्येव अस्ति अतः आसर्वनाम्नः इति आकारादेशः अपि नास्ति तद्दर्शः इति रूपं सिद्धरूपम् अस्ति कणि तु कित्वा गुणो न स्यात् यदि कण् प्रत्ययः भवति इत्युच्यते अत्र तद्दर्शः इति रूपे गुणः न स्यात् अत्र तद्दर्शः तद् चूसर्पूर्वक दुषिधातोः अण् तद् दृश्यु अण् इत्यस्ति इदानीम् अणः निर्गं स्वीकृत्य सार्वधातुकत्वं स्वीकृत्य निर्गं मास्तु अनित्यमान आगतापितत्वं स्वीकृत्य पुगन्तलघुपदस्य च इत्यनेन लघुपदगुणः लघुपदगुणः अपरत्वं च भूत्वा तद्दर्शः इति रूपं सिद्धं यदि कण् प्रत्ययः भवति इत्युच्यते तर्हि कण् प्रत्ययस्य कित्वात् गुणः न स्यात् किं विचयति निषेधस्य सत्त्वात् तच्चब्दे उपदे क्विन् उपपदसमासे सुब्लिकि तद्विषिति स्थिते नाम एवञ्च तत् प्रत्युदाहरणं सम्पन्नं तदनन्तरं तादृगिति प्रक्रिया कथं सिद्ध्यति इति अग्रे वामनवर्गं विचारः आगतः तदर्थम् आसर्वनाम्नः इति सूत्रप्रस्तावः कृतः एवञ्च सूत्रार्थः अत्र सम्पन्नः अवसितः अत्र सूत्रार्थः अवसितः किञ्च दत्तम् अनन्तरम् अत्र अग्रे प्रक्रियायां गतम् अतः इदानीं न दृश्यते अग्रे वयं सर्वे अवगच्छन्ति मन्ये वयम् इदानीं केवलं सूत्रार्थः कथम् उपवर्तितः इत्येव विचारयामः न प्रक्रिया तस्य कथमस्ति इति न अतः प्रौढमनः तत्त्वबोधिन्यां किम् उक्तम् इति पश्यामः एतादृशम् इति कण्यन्तस्य तु उदाहरणं तादृशः यादृशः इत्यादि तच्च अत्र नोक्तं हलन्तेषु अनुपयोगात् प्रक्रियायाम् इदानीं कण्यो यदादिषु दिशो अनालोचने कञ्च इति सूत्रमस्ति इदानीम् अत्र कौमुदी प्रस्तावः ग्रन्थः कथमस्ति इत्युक्ते शकारान्तप्रक्रियायाम् अस्ति शकारान्तप्रक्रियायां कण्यन्तस्य सम्भवः एव नास्ति कर्मप्रत्ययः भविष्यति तर्हि तादृशा यादृशा इति अनन्तप्रातिपदिकं सिद्ध्यति कर्मप्रत्ययः भवति तर्हि
तादृश यादृश कन्यस्यत्र ञकारककारौ इतो अमातु तिष्ठते तादृशु यादृश दृशु पूर्वं तद्धितस्य आकारादेशे तादृश एवं यादृश एवं च कन्यप्रत्ययः भवति तर्हि यादृश तादृश इति अदन्तप्रातिपदिकं लभ्यते। इदानीं तु वयं कौमुदीग्रन्थरीत्या शकारान्त प्रक्रियायां इति कृत्वा अत्र क्रिप्रत्ययस्य एव उदाहरणं ఇదం శబ్ద అన్ని శబ్దాలు చెప్పరు సర్వనామ శబ్దాలు ఎన్ని అన్ని చెప్పారంటే వేరే దగ్గర ఎక్కడికి వెళ్తారు సర్వనామ శబ్దాలు ఎన్ని అన్ని సర్వనామ శబ్దాలు తీసుకున్న ఉదాహరణ చెప్పరు అట్లయిందా అంటే అలా చెప్పచ్చు అలా చెప్తే ఇంకా పెద్ద గ్రంథం అయిపోతుంది ఇది సార్ 30 సర్వనామాలు చెప్పారు కొన్ని త్యదాదులు అనుకున్నాను 10 ఎన్నో ఉన్నాయి ఇప్పుడు ఆ 10 త్యదాదులని ఉదాహరణలు చెప్పుకుంటే ప్రతి ఇంకా గ్రంథం పెద్దదైపోతుంది అన్నిటిని చెప్పరు ఒకటో రెండో చెప్తారు ఇచ్చారు అంతే వాళ్ళు ఇక్కడ ఇత్యాది అని అన్నారు తాదృశ యాదృశ ఇత్యాది అని అన్నారు వాళ్ళ ప్రయోజనం అనుభవం కన్యంతస్య ఉదాహరణం తాదృశో యాదృశ ఇత్యాది తచ్చ అత్ర నోక్తం హలంతేషు అనుపయోగः एवं तादृश यादृश इत्यादिकं सर्वमपि हलन्तं सम्पद्यते इति कृत्वा अदन्तशब्दाधिकाराय शब्दाधिकारप्रक्रियायामेव वक्तव्यम् अत्र तत् न उपपद्यते हलन्तेषु अदन्तस्य उदाहरणकथनं न उपपद्यते इति कृत्वा अत्र तन्नोक्तम् परन्तु क्विन् प्रत्ययेन साकं कण् प्रत्ययः भवति इति कृत्वा कण् प्रत्ययः अत्र परम्परासम्बन्धेन प्रदर्शितः तावदेव रामः रामो रामः इत्यत्रैव सर्वनामशब्देषु सर्वशब्दानन्तरम् एतदपि वक्तव्यम् आरब्धविशेषशब्दत्वेन स्वीकृत्य परन्तु आरब्धे एव इदमुच्यते तर्हि इतोपि उन्नताः भविष्यन्ति इति कृत्वा इदं नो साधनसत्त्वे उच्यते तर्हि कथम् अनन्तरम् अनालोचने किं तं पश्यति तत्तशः कर्मण्यं तादृशादेस्तु रूढिशब्दत्वात् असतापि अवयवार्थेन व्युत्पाद्यन्ते एवं मध्ये अवयवार्थः नास्ति चेदपि अत्र रूढिशब्दः इति स्वीकर्तव्यम् अत एव अज्ञानार्थात् विषयः इति संगच्छते एतदर्थमेव अनालोचने इति चरितार्थं भवति इति तत्र पठनव्यदयं वयं दृष्टवन्तः यदि अयं रूढिशब्दः इति न उच्यते तदा अनालोचने इति नापेक्षितमेव अनालोचने नाम किम् इत्युक्ते द्विषधातोः यः अर्थः सः नास्ति तर्हि इत्यर्थः द्विषधातोः यः अर्थः सः नास्ति तर्हि इत्युक्ते किं रूढिशब्दः भवति तर्हि अयं न भवत्येव नाम यौगिकार्थः यदा भवति तदा एव भवति द्विषधातोः यः अर्थः भवति स एव अस्ति तर्हि भवति इत्युच्यते तर्हि नाम अनालोचने इति व्यर्थमेव एवञ्च अनालोचने इति व्यर्थं सत् अत्र रूढ्यर्थः नैव रूढ्यर्थः एव स्वीकर्तव्यः यौगिकार्थः न स्वीकर्तव्यः इति अत्र उच्यते अनालोचने इति पदेन आचार्यः सूचयन्ति पाणिनेयः एतावत्पर्यन्तम् उक्त्वा भाष्ये तु कर्मकर्तरि व्युत्पत्तिर्दर्शिता यथा पर्वञ्जलि तथा अत्र भाष्ये तु कर्मकर्तरि व्युत्पत्तिर्दर्शिता तमिव इमं पश्यन्ति जनाः सैव अयं पश्यति ज्ञानविषयो भवति इत्यर्थात् अज्ञानार्थात् तु संगच्छते सैव अयं पश्यति इत्यत्र सैव अयं पश्यति इत्यस्ति तत्र पश्यति इति त्रिशुधातोरर्थः कः इत्युक्ते अयमेव ज्ञानविषयः भवति नाम चक्षुरिन्द्रिय संयोगाश्रयत्वेन अयमेव अस्ति गतकक्षायाम् उदाहरणं दृष्टवन्तः कश्चन नरः नाम रामादीं बुद्धौ कृत्वा तथा नटति इदानीं प्रेक्षकः किं करोति इत्युक्ते प्रथमं तं दृष्ट्वा इमं नटं साक्षात् रामं मन्यते तमिव अमुं पश्यति तमिव अमुं नाम दशरथापत्यं श्रीराममिव अमुं नटं पश्यति दशरथापत्य श्रीराममिव अमुं नटं पश्यति इत्युक्ते इति पूर्वतनस्थितिः
इदानीम् एवं भूतः नटः किं करोति इत्युक्ते सः स्वयमेव श्रीरामं मन्यमानः श्रीराममिव आत्मानं प्रकटीकरोति। मलभिन्नः श्रीरामः श्रीरामाभिन्नः अहम् इति मन्यमानः श्रीराममेव तन्वा प्रकटीकरोति स्वेन आत्मना। इदानीं श्रीराम इव अयं नटः प्रकटीकरोति इत्यस्य तात्पर्यं किम्? नाम श्रीरामः एव अयं श्रीरामस्य अस्य नटस्य एवं प्रेक्षकस्य च सम्बन्धः। कः सम्बन्धः? चक्षुसम्बन्धेन ज्ञानं नाम चक्षुः प्रेक्षकस्य चक्षुषः एवं नटस्य च सम्बन्धः संयोगसम्बन्धः। अस्य नटस्य श्रीरामस्य च प्रायः अभेदसम्बन्धः। आत्मना सः एव मन्यते इति कृत्वा। एवञ्च इदानीम् अत्र दृश्यधातोः अर्थः कः इत्युक्ते ज्ञानविषयत्वम् अर्थः जातः। नाम अयमेव ज्ञानविषयः कः इत्युक्ते प्रेक्षकचक्षुषः नटः ज्ञानविषयः भवति। इदानीं नटः ज्ञानविषयः भवति इति यदा उच्यते तदा ज्ञानविषयत्वं ज्ञानं च एकं नास्ति, अन्यत्। ज्ञानविषयः अन्यः, ज्ञानम् अन्यत्। एवञ्च अत्र ज्ञानविषयः भवति इति यदा उच्यते तदा अज्ञानार्थः धातुः अस्ति इति कृत्वा तत्र तादृक् इति प्रयोगः उपपद्यते। इदानीं ज्ञानं नास्ति। तादृक् इत्यस्य अर्थः कः इत्युक्ते तमिव इमं पश्यन्ति तादृशः अहं सः नटादिः स्वयं स्वेन आत्मना तत्त्वेन आत्मानं दर्शयति। यदा एवं दर्शयति इत्युच्यते तदा इदानीं प्रेक्षकस्य चक्षुषः तस्य नटस्य च यः सम्बन्धः सः नाम ज्ञानविषयतासम्बन्धः अस्ति। एवं कृत्वा अत्र नाम अज्ञानार्थत्वम् अस्ति इति कृत्वा अत्र तादृक् इति कण्प्रत्ययः वा क्रिङ्प्रत्ययः वा उपपद्यते इति तत्त्वबोधिन्याम् एवं पूरितम्। तमिव इमं पश्यन्ति जनाः सैव अयं पश्यति ज्ञानविषयो भवति इत्यर्थात् अज्ञानार्थात् इति तु सङ्गच्छते। सङ्गच्छते इत्युक्तं कथम् इत्युक्ते भाष्ये मुक्तं। भाष्ये किमुक्तं? कर्मकर्तरि उदाहरणम् उक्तम्। इदं सर्वम् उदाहरणं भाष्ये उक्तम्। अतः भाष्ये यथा उक्तं तद्वत् कर्मकर्तरि अत्र विग्रहः वक्तव्यः, तत्सम्बन्धि उदाहरणं वक्तव्यम् इति एवम् उक्त्वा एवञ्च अयं विषयः अत्र समापितः प्रवर्णनवर्णनं तत्त्वोधिन्याम्। अनन्तरम् अकारान्तादेशः नाम अकारादेशः सति अकारादेशे सति तु अतो गुणः स्यात् इति अग्रे गतम्। आसवर्णः इत्यस्य सूत्रार्थनिर्णयार्थं पुनः अग्रे गतम्। एवञ्च अस्य सूत्रस्य अर्थः अत्र सम्पन्नः। वस्तुतः पतञ्जल्यां यदुक्तं तदत्र स्वीकृतं, भाष्ये यदुदाहरणं तदपि पतञ्जल्यां स्वीकृतम्, अत्रापि स्वीकृतम्। एवञ्च पतञ्जलि एतावत्पर्यन्तं नाम तत्त्वबोधिनी च सम्पन्ना। इदानीम् अस्माभिः अत्र सिद्धान्तः द्रष्टव्यः। सिद्धान्तः द्रष्टव्यः इत्युक्ते किं द्रष्टव्यम् अस्माभिः? सिद्धान्तः इत्युक्ते कौमुदी सिद्धान्तः न भवति। प्रौढमनोरमा कञ्चन सिद्धान्तं बोधयति। वस्तुतः दीक्षितानां सिद्धान्तः इत्युक्ते शब्दकौस्तुभः। एवं तदीय व्याख्यानानि एवं नाम लघुशब्देन्दुशेखरः इत्यादिकं सर्वम् एतत् सर्वम् आधुनिकमतत्वेन मन्यते। एतस्यापि भाष्यमेव प्रमाणम्। भाष्यं दूरे कृत्वा किमपि न लिख्यते। एतावत्पर्यन्तम् इदं कौमुदी काशिका विचारः। अनन्तरम् अत्र आधुनिकसिद्धान्तः कः इत्युक्ते वस्तुतः इदं सूत्रमेव नापेक्षितम्। इदं सूत्रमेव नापेक्षितम् एकं परमसिद्धान्तः सः। अत्र इदानीम् अस्माभिः कथं साधितं? त्यदादिषु उपपदेषु दृश्यधातोः कण्प्रत्ययः उक्तः,
परन्तु त्यदादिषु उपपदेषु कण् प्रत्ययः नापेक्षितः, न विधातव्यः। तर्हि यदि त्यदादिषु दृष्टातः कण् प्रत्ययः न विधीयते तर्हि तादृक् इत्यादि रूपाणि कथं सिद्ध्यन्ति इति प्रश्नः। इति रूपाणि कथं सिद्ध्यन्ति इत्युक्ते तद्धितवृत्त्या इमं नाम प्रयोगं साधयामः। अत्र कृतवृत्तिरेव नास्ति। एतावत्पर्यन्तं वयं कृदन्तप्रकरणे भूत्वा इदं सर्वं विचारं कृतवन्तः। वस्तुतः इदं कृदन्तप्रकरणसम्बन्धः एव अत्र नापेक्षितः। तर्हि तद्धिताधिकारे इमे प्रत्ययाः न सन्ति खलु, एतत् सम्बन्धि प्रत्ययाः वा न सन्ति। तद्धिताधिकारस्तु तद्धिताः इत्यारभ्य चतुर्थाध्यायस्य प्रथमपादमारभ्य पुनः पञ्चमाध्यायस्य चतुर्थपादं यावत् तद्धिताः उक्ताः। तत्र कुत्रापि एवं विधप्रत्ययः नोक्तः। तर्हि तद्धिताधिकारे कथं वा साधयामः इति पुनः प्रश्नः। तदेव तत्र साध्यते पश्यामः। एवञ्च तत्र तद्धिताधिकारे इमे प्रतिकृतौ इति कश्चन अधिकारः अस्ति। इवार्थप्रकरणमस्ति। इमे प्रतिकृतौ नाम इवार्थप्रतिकृतौ नाम कणादिप्रत्ययाः भवन्ति इति तत्र इमे प्रतिकृतौ रामस्यैव प्रतिकृतिः इत्यादिकं स्वीकृत्य कणादिप्रत्ययः तत्र विहितः। तत्र अधिकारे योजयामः। दृशु तत्र अधिकारे इमान् वयं योजयितुं शक्नुमः। एवमेव अन्यत् सूत्रमस्ति आकारादेशविधानार्थं। इदानीं दृग्दृशवतुषु इति एकं सूत्रमस्ति। दृग्दृशवतुषु इत्यस्य अर्थः कः? दृग्दृशवतुषु परेषु पूर्वविद्यमानस्य सर्वनाम्नः आकारादेशो भवति इति तस्य अर्थः। नाम आसर्वनाम्नः इत्यनन्तरमेव दृग्दृशवतुषु सूत्रमस्ति। आसर्वनाम्नः इत्यनन्तरमेव अस्ति। इदानीं दृग्दृशवतुषु इति सूत्रं कथञ्चित् उक्तं। तस्मिन् सूत्रे नाम दृक्षे च इत्यनेन वाक्यम् उक्तं। दृक्षे इत्येतस्मिन् परेऽपि पूर्वविद्यमानस्य आकारादेशः भवति इति वक्तव्यम् इति वाक्यम् आरब्धम्। दृग्दृशवतुषु दृक्षे चेति वक्तव्यम् इत्यस्ति। इदानीं दृक्षे चेति वक्तव्यम् इति वाक्यं स्वीकृत्य अत्र दृश्यधातोः क्षप्रत्ययोपि विधेयः इति वाक्यम् अत्र योजितम्। दृक्षे चेति वक्तव्यम् इति वाक्यं तत्रत्यं वाक्यं स्वीकृत्य तदाकार नाम तत्समानार्थबोधनाय अत्र नाम क्षोभि दृक्षेश्च नाम दृश्यश्च क्षप्रत्ययः अपि वक्तव्यः इति अत्र वाक्यम् उक्तम्। इदानीम् अत्र वाक्यम् उक्त्वा इदं सूत्रम् उक्त्वा इदं सर्वं किमर्थं? कथञ्चिदपि दृक्षे चेति वक्तव्यम् इति वाक्यबलेन अस्माभिः क्षप्रत्ययः यथा ऊह्यते तत् समानाधिकरणेन तत्र दृक् दृश दृक्ष इति त्रयः प्रत्ययाः इति वक्ष्यामः। इदानीं प्रत्ययाः एव इमे त्रयः। दृक् दृश दृक्ष इति त्रयः प्रत्ययाः। एतेषु त्रिषु प्रत्ययेषु नाम तच्छब्दात् नाम तच्छब्दस्य आकारः नाम सर्वनाम्नः आकारादेशः भवति इति वक्तुं शक्यते। तेन तादृक् यादृक् इत्यादीनि रूपाणि सिद्ध्यन्ति। इदानीम् अत्र नूतनप्रत्ययकल्पनमेव कृतं। कृद्रीत्या अत्र किं जातं? कृद्रीत्या त्यदादीनि उपपदानि दृश्यधातुः अनन्तरं कण्प्रत्ययः। इदानीम् इदं त्यक्त्वा दृक्ष्ये चेति वक्तव्यम् इति वार्तिकं सामान्यापेक्षज्ञापकं स्वीकृत्य दृक्ष्ये चेति वक्तव्यम् इति वार्तिकं विशेषापेक्षज्ञापकम् इति उच्यते। तर्हि केवलं सप्रत्ययः अस्ति इति वक्तव्यम्। इदं सामान्यापेक्षं ज्ञापकम् इति वदिष्यामः। तदा दृश्यदृक्षु दृक्ष इति त्रयः प्रत्ययाः अत्र लभ्यन्ते। त्यदिति उपपदं दृक्दृश दृक्ष इति प्रत्ययाः। इदानीं तद्धितवृत्तिः इति पक्षे इमे प्रत्ययाः।
कृद्वृत्तिः इति पक्षे इमे प्रत्ययः न कृद्वृत्तिः इति पक्षे त्यदादिषु उपपदेषु दृश्यधातोः कन् प्रत्ययः भवति क्विन् प्रत्ययश्च भवति इत्येव अर्थः परन्तु यदा इदानीं त्यदादिषु पदेषु त्यदादिषु पदेषु दृश दृक्ष प्रत्ययाः भवन्ति इति वदिष्यामः यदा एवम् उच्यते तदा नाम क्विन् त्यदादिभ्यः विशेषतया दृशिधा त्यदादिषु उपपदेषु दृशिधातोः क्विन् प्रत्ययः न विधातव्यः कन् प्रत्ययश्च न विधातव्यः अत्र प्रत्ययाः एव अत्र दृक्ष इति त्रयः प्रत्ययाः इति उच्यते इति अत्र तद्धितरीत्या अत्र वर्णनं कृतम् कन् प्रत्ययः एव नास्ति इदानीं तद्धितवृत्तिः इति मते कन् प्रत्ययः एव नास्ति अत्र तादृक् इत्यादि तादृशः इति कथं सिद्ध्यति इत्युक्ते तद्धितवृत्त्या सिद्ध्यति अत्र क्विनः वा कणः वा अपेक्षा एव कन्यः वा अपेक्षा एव नास्ति तदेव अत्र कारिका इमे एव तद्धितप्रत्ययाः नाम दृक् दृश दृक्ष इति तद्धितप्रत्ययः अस्मिन् पक्षे इदमपि भाष्यम् आसीत् चेत् उक्तं भाष्ये अन्त्यभाष्यस्य वाक्यं पश्यामः अत्र इयं कारिका अस्ति यादृगादौ सूत्ररीत्या कर्मकर्तरि कृत्स्मृतः यादृगादौ सूत्ररीत्या कर्मकर्तरि कृत्स्मृतः कन् वा क्विन् वा कृत् प्रत्ययः भाष्यकारे विवादे अत्र दृग्दृशौ तद्धितौ स्मृतौ भाष्यकारे विवादे अत्र नाम यादृक् इत्यादि रूपसिद्ध्यर्थं भाष्यकारैः इवार्थे दृग्दृशौ प्रत्ययो एवं दृक्ष प्रत्ययश्च अत्र स्वीकृताः भाष्यकारैः स्मृताः एवं च अत्र वृत्तिरेव नाम तात्पर्यभेदः अस्ति कृद्वृत्तिः भवति तर्हि अन्यः अर्थः तद्धितवृत्तिः भवति तर्हि अन्यः अर्थः इदानीं किमर्थमेवं वक्तव्यं जातम् इत्युक्ते ज्ञानविषयो भवति इत्यतः तद्धितवृत्त्या एव सर्वात्मना अनायासेन बुध्यते इति स्यात् अतः अत्र नाम कृद्वृत्तिरेव नास्ति इति तदेव भाष्ये इदं भाष्यस्थं वाक्यम् अत्र एकं क्षणम् अत्र वस्तुतः अयं विचारः कुत्र अस्ति इत्युक्ते गिड्ढानिन् इति सूत्रे अस्ति गिड्ढानिन् सूत्रे ठक् टञ् कञ् कोरपः इत्यस्ति तत्र कञ् कोरपः इत्यत्र विचारः कञ् इत्यनेन किं स्वीकर्तव्यम् इति विचारः शब्दकौस्तुभे कृतः तदेव तत्रत्यं भाष्यं स्वीकृत्य एव अत्र उक्तं भाष्यं परित्यज्य नोच्यते कृद्वृत्ति तत्र वाक्यद्वयमस्ति एकवारं पठन्तु मम पुस्तकम् इदानीम् उद्घाटितं नास्ति विवादे तद्धितः पूर्वं वाक्यं किमस्ति पूर्वतनं वाक्यम् अन्यत् किञ्चित् अस्ति एकं क्षणम् तद् अस्ति एव तस्मात् पूर्वं किञ्चित् कर्मणि कृत्य अनुपपत्तिः इति किञ्चित् वाक्यमस्ति कृदन्तानुपपत्तिस्तु अत्र कृत्प्रत्ययः नोपपद्यते नाम अत्र इमौ कृत्प्रत्ययो इति वक्तुमेव न शक्यते इत्याशयः कृदन्तानुपपत्तिस्तु अत्र तादृक् तादृश इत्यादिकं कृदन्तमित्येव
न उपपद्यते किमर्थं तस्य अर्थं एकवारं पठन्तु दृशेः कर्तरि कृत्य इत्युक्तम् इति कृत्वा कर्तृमध्ये प्रत्ययः प्राप्नोति अतः अत्र नाम प्रथमं तस्य समाधानम् उक्तं कर्मकर्तरि प्रत्ययः इति समाधानम् उक्त्वा कर्मकर्तरि प्रत्ययः नास्ति तद्धितादेव इमो प्रत्ययो इत्युच्यताम् इति अग्रे भाष्ये उक्तम् इदं सर्वं भाष्ये एव अस्ति परन्तु अत्र अनयोः वार्तिकयोः कः सिद्धान्तपक्षः कः पूर्वपक्षः इति न ज्ञायते कृद्वृत्तिः इति स्वीकृत्य कर्मकर्तरि उदाहरणम् इति स्वीकर्तव्यं वा अथवा इयं कृद्वृत्तिरेव नास्ति सर्वात्मना तद्धितवृत्तिरेव इयमिति स्वीकर्तव्यं वा यथा उदाहरणं प्रदर्शितं तस्य विवरणं च कृतम् एवं तद्धितप्रत्ययः इत्यपि उक्तम् इदानीम् अनयोः कः पक्षः स्वीकर्तव्यः इति शङ्का तस्याः शङ्कायाः समाधानत्वेन नूतन चिन्तनम् अस्ति इदानीं पूर्वतन पद्मञ्जर्यां वा न्यासे वा तद्धितप्रत्ययविचारः नास्ति तद्धितवृत्तिः इति कुत्रापि न स्पृष्टमपि परन्तु स एव सिद्धान्तपक्षः इति आधुनिकैः इत्युक्ते एतैः भाष्यं परित्यज्य इदं न उक्तम् पूर्वतनाः मूढाः आधुनिकाः श्रेष्ठाः इति वयं वक्तुं न शक्नुमः नाम इमो तद्धितो द्रष्टव्यो इति वाक्यमपि भाष्ये एव अस्ति अत्र कृतन्तमिति कर्मकृत् इदमुदाहरणमित्यपि भाष्ये एव अस्ति अतः अत्र किं कर्तव्यम् इत्युक्ते शब्दकौस्तुभे एतैः उक्तं सूत्ररीत्या इमो कृतौ भाष्यरीत्या इमो तद्धितौ एवञ्च पक्षभेदः अत्र स्थितः इदानीं कः पक्षः अस्माभिः स्वीकर्तव्यः इत्युक्ते अग्रिमो वैयाकरणे नाम इतोपि व्याख्यातुभिः किम् उक्तम् अत्र सिद्धान्तभाष्यं तद्धितवृत्ति परं भाष्यमेव कर्मकर्तृप्रत्ययः इति पूर्वपक्षी भाष्यम् एकदेशी भाष्यम् अद्यावधि एवं चिन्त्यते परन्तु अग्रिमकाले इदं चिन्तनं तिष्ठति वा न ज्ञायते एतावत्पर्यन्तं प्रौढमनोरमा शब्दकौस्तुभम् एवं प्रदीपस्य उद्योतव्याख्यानं च स्वीकृत्य अस्माभिः एवम् उच्यते एवम् एकं क्षणं तत्र प्रदीप उद्योतपङ्क्तिः एकवारं पठामः पुस्तकं द्वितीयाध्याये द्वितीयपारिसूत्रम् अत्र पुस्तकं निकाटमेव अस्ति परन्तु अग्रे कुत्रापि द्वितीयपारि परन्तु सत्यं परन्तु अत्र सूत्रकाराणां मतमिदं वार्तिककाराणां मतमिदं सूत्ररीत्या एकः प्रयोगः भाष्यरीत्या एकः प्रयोगः इति सम्प्रदायः नोच्यते सूत्रकारैः यल्लक्ष्यं साध्यते भाष्यकारेणापि तल्लक्ष्यं तथैव साधनीयं सूत्रकारभाष्यकारयोः मतभेदः नैव अङ्गीकर्तव्यः एवं वार्तिककाराः अपि वार्तिककार सूत्रकार भाष्यकाराणां मध्ये अस्माभिः अभेदः अङ्गीक्रियते सर्वे त्रयः अपि मिलित्वा परस्पर अविरुद्धमर्थं वदन्ति इति अस्माकं सिद्धान्तः स एव आपाततः किञ्चित् सूत्रभेदत्वेन वार्तिकव्याख्यानत्वेन दृश्यते तत्तु अस्माभिः स्थलभेदमाश्रित्य परिष्करणीयम्
सः सिद्धान्तः अस्माकं नास्ति। शब्दाः नित्याः। सूत्रकाराणां मते ये शब्दाः ते शब्दाः नित्याः। अस्मिन् समये इमे शब्दाः न सन्ति, अस्मिन् समये इमे शब्दाः न सन्ति इति वक्तुं न शक्नुमः। एवं सम्प्रदायः एवमस्ति। सम्प्रदायः एवमस्ति इत्युक्ते तथा एव शास्त्रं प्रवृत्तं। परन्तु एकं तु अङ्गीक्रियते, शब्दाः नित्याः, परन्तु कालं निमित्तीकृत्य तेषां दर्शनादर्शनं भवति। क्वचित् केचन शब्दाः दृश्यन्ते, क्वचित् न दृश्यन्ते। वार्तिककाराणां काले यावन्तः शब्दाः ते सर्वेपि सूत्रकाराणां काले, भाष्यकाराणां च काले सन्त्येव। वस्तुतः व्याकरणम् अनादि इति वदामः इति कृत्वा अनादेः कालात् इमे शब्दाः सन्ति। शब्दमाश्रित्येव सृष्टिः जाता इति अस्माकं सिद्धान्तः। सृष्टिमारभ्य मानवानाम् उत्पत्त्यनन्तरं मानवैः शब्दः भाषा सृष्टा इति अस्माकं मतं नास्ति। शब्दः एव सृष्टये मूलम्। तदेव भूमिचेराक्षरं ब्रह्म, वागेव ब्रह्म, वाग्वे ब्रह्म इति बहवः मन्त्राः सन्ति। अस्माकं मतं तथा अस्ति। अत्र प्रदीपे कर्मण एव सौकर्यात् कर्तृत्वविषये कर्मकर्तरिप्रत्ययः क्रियते इति तत्र त्यक्तम्। तत्र उद्योगे एवं विचार्यते। भाष्ये विवाद्य अयं तथित इति प्रतीकं स्वीकृत्य उद्योतः नाम उद्योते एवम् उक्तम्। अयं भावः यथा दृग्दृशप्रतिष्ठिति सूत्रे दृश्ये चेति वार्तिकबलात् अनुक्तोऽपि सः कल्प्यते, तथा इवाधिकारे तथिते त्यदादिभ्यः दृग्दृश दृक्षप्रत्ययाः कल्प्याः। दृशः तिक्त्वा च नीवपि सिद्धयति तिष्ठानीम् इति सूत्रे कर्मग्रहणमपि नकारेण लाभम्। दृश तदेव प्रदीप उद्योतव्याख्याने एवमस्ति। तत् वयम् इदानीम् उद्योतं पश्यामः। उद्योतः इत्युक्ते भाष्यस्य प्रदीपोद्योतः। भाष्यस्य प्रदीपव्याख्यानमस्ति, तस्य उद्योतव्याख्यानमस्ति। इदम् उद्योतव्याख्यानं शेखरकर्तृभिः नागेशैः कृतम्। नागेशैः इदं प्रायः प्रदीपम् अनुसरति, परन्तु प्रदीपं क्वचित् खण्डयति च। नागेशानां ग्रन्थाः एवमेव ते अपेक्षितसमये मण्डनम्, अनपेक्षितसमये खण्डनं च कुर्वन्ति। कौमुदीग्रन्थस्यापि एवमेव अस्ति, विमर्शनात्मकशैली तेषाम्। अपेक्षितसमये अवश्यम् उत्तमम् अत्युत्तमम् इति मण्डयन्ति, अनपेक्षितसमये खण्डयन्ति। अस्माकं चन्द्रशेखरगुरूणामेव अपेक्षितसमये मण्डनम्, अनपेक्षितसमये खण्डनम्। एतेषां लक्ष्यं किञ्चित् भाष्यस्य सम्यक् अवबोधः भवेत्, भाष्यसिद्धान्तः सर्वैः आधृतः भवेत् इत्येव एतेषां लक्ष्यम्। भाष्यसिद्धान्तः आधर्तव्यः इत्युक्ते एतेषां मतम् आश्रित्य क्वचित् एतत् पूर्ववर्तिभिः भाष्यसिद्धान्तः सम्यक् न ज्ञातः। पूर्वपक्षभाष्यं किं, सिद्धान्तभाष्यम् इति किम् इति बहुत्र बहूनां संशयः आसीत्। इमाः संशयाः शङ्काः दूरीकृत्य एतैः
लघुशब्देन्दुशेखरः वा भक्शब्देन्दुशेखरः वा उद्योतः वा अथवा लघुमञ्जूषा वा एवं बहवः ग्रन्थाः एतैः लिखिताः। सर्वेषु ग्रन्थेषु एतेषां लक्ष्यमिदमेव भाष्यसिद्धान्तः अवश्यमत्र नाम स्थापनीयः। भाष्यसिद्धान्तः वास्तविकसिद्धान्तः स्थापनीयः, न तु नाम कल्पितसिद्धान्तः। भाष्ये उच्यते इति अत्रापि काशिकायाम् उक्तं, न्यासे उक्तं, पतञ्जल्याम् उक्तं, कौमुद्याम् उक्तं, मनोरमायाम् उक्तं, सर्वत्रापि उक्तं। परन्तु भाष्यसिद्धान्तः तैः सम्यक् न ज्ञातः, अतः तैः तथा उक्तमिति एतैः इमे ग्रन्थाः रचिताः। यथा भाष्यं तादृशमस्ति, भाष्ये एकस्य प्रश्नस्य बहवः समाधानविशेषाः भवन्ति। इदानीं तेषु समाधानेषु कस्य समाधानं नाम श्रेष्ठमिति वयं न जानीमः, तत्रैव संशयः जातः सर्वेषाम्। तेषाम् अतिरिच्य नाम इमे एव श्रेष्ठाः पक्षाः, इमे सिद्धान्तविचाराः इति एतेषां विचारं स्वीकृत्य इदानीं व्याकरणशास्त्रं चलति। एते प्रायः 300 वर्षेभ्यः पूर्वम् आसन्। तस्मात् पूर्वं प्रायः 400 वर्षेभ्यः पूर्वं दीक्षिताः आसन्। तस्मात् पूर्वं काशिकागारः, न्यासपतञ्जलिकर्तारश्च। एवञ्च अद्यावधि इदानीं वयं नागेशसिद्धान्तानेव कर्मसिद्धान्तत्वेन मन्यामहे। परन्तु अग्रिमशतत्रये किं भविष्यति वयं न जानीमः। एतावत्पर्यन्तम् अस्माकं चिन्तनम् एवम् अस्ति। सर्वस्मिन् कालेपि एतदेव श्रेष्ठमिति मन्यते, परन्तु न ज्ञायते। प्रायः वयं व्याकरणस्य इतिहासं पश्यामः तर्हि प्रतिवर्षे शतत्रयं महान् भेदः जायते। केवलं व्याकरणे एव न, सर्वेषु शास्त्रेषु। न्यायेपि नाम गौतमन्यायसूत्राणि सन्ति। गौतमन्यायसूत्राणि प्रायः इदानीं तथा बहुभिः न पठ्यन्ते। यथा पाणिनीयव्याकरणसूत्राणि तथा न्यायसूत्राणि सन्ति, कल्पसूत्राणि सन्ति, वेदान्तसूत्राणि सन्ति, मीमांसासूत्राणि सन्ति। अस्माकं सूत्रवाङ्मयम् अत्यन्तं श्रेष्ठं। परन्तु अग्रिम नाम वर्तिभिः पण्डितैः किं क्रियते इत्युक्ते सूत्रसिद्धान्तान् आश्रित्य एव विचारं कृत्वा तत्र विशिष्य सिद्धान्तः कः इति स्वप्रज्ञया स्थाप्यते। एवं स्थापनेन मध्यवर्ती ग्रन्थाः प्रत्याख्याताः भवन्ति। एतेषां प्रत्याख्याने तेषां तात्पर्यं नास्ति, मूलग्रन्थ स्पष्ट अवगमनाय एव तेषां यत्नः। तत्र मध्ये प्रत्याख्याताः भवन्ति बहवः ग्रन्थाः, बहवः विचाराश्च। अत्र एवं नास्ति, अत्र बहुधा विचारं कृत्वा सिद्धान्तस्थापनम् एतत्तु आधुनिक भवतीनाम् आशयः दशवारं कथनेन असत्यं सत्यं भवति तथा शास्त्रेषु तथा नैव भवति। शास्त्रेषु सर्वदा सत्यमेव भवति, सत्यमेव इतोपि विशुद्धं भवति इति वदेम। स्वर्णं बहुवारम् अग्निना संयोगेन इतोपि स्वर्णमेव स्फुटम् इतोपि प्रकाशते। पूर्वमपि प्रकाशः आसीत्, तथा प्रकाशः आसीत्, तथापि प्रकाशः आसीत्, परम् अग्निना संयोगेन पुनः प्रकाशते अतिशयः प्रकाशः भवति। एवं स्वीकर्तव्यं। नाम असत्यस्य सत्यत्वेन प्रामाणिकत्वमपि अस्ति, परन्तु तत् अस्माभिः शास्त्रज्ञैः न अङ्गीक्रियते। असत्यं तदेव साधुशब्द असाधुशब्दविचारे विचारितम्। इदानीम् असाधुशब्दाः बहुवारं प्रयत्नेन साधुशब्दत्वेन विपरिणमन्ते। तेन किं भवति, साधुशब्दं यः कश्चित् स्मरति तर्हि तस्य बोधः न भवति, असाधुशब्दं स्मरति चेदेव तस्य बोधः भवति। तत्र किं जातम्, असाधुशब्दः साधुशब्दत्वेन विपरिणतः। असाधुशब्दः कश्चित् साधुत्वेन विपरिणतः, इदानीं तस्य बोधस्तु असाधुनेव भवति। एवं रीत्या साधुत्वेन सम्पन्नस्य
धर्मोत्पादकत्वम् अस्ति वा न वा इति विचारः। वस्तुतः सः असाधुशब्दः बहुवारं बहुभिः जनैः प्रयुक्तत्वात् तस्य विस्मरणं सर्वात्मना जातं। साधुशब्दस्य केवलम् असाधुशब्दस्य प्रयोगः जातः। एवंविधः असाधुशब्दः अर्थबोधं तु अवश्यं जनयति। साधुशब्दस्मरणं विनापि अर्थबोधं जनयति। साधुशब्दः अयमिति यः न जानाति सः अपि असाधुशब्दं स्मृत्वा अर्थबोधं नाम करोति, अर्थबोधं प्राप्नोति। परन्तु तस्य धर्मोत्पादकत्वं नास्ति। असाधुशब्दः असाधुशब्दः एव। शास्त्रेषु नाम बहुवारं कथनेन अशास्त्रीयं शास्त्रीयमेव भवति। अशास्त्रीयम् अशास्त्रीयमेव बहुभिः प्रमाणैः इदमेव शास्त्रीयमिति स्थापनम् अपेक्षितं। बहुभिः प्रमाणैः स्थापनम् अपेक्षितं। सयुक्तिकं स्थापनं, सयुक्तिकम् आस्तिकं नाम मूलग्रन्थ अधूरं यदस्ति तत्तु अङ्गीक्रियते। तथैव एतावत् आगतम्। अस्तु, वयम् अमुं विचारमध्ये किञ्चित् दृष्टवन्तः। परन्तु इतोपि अस्ति, सर्वस्मिन् सूत्रे एवमेव भवति। अग्रिमं विचारम् अग्रिमकक्षायां करिष्यामः। एवञ्च आधुनिकरीत्या अत्र दैवाद्ये तद्धितप्रत्ययाः सन्ति। वस्तुतः अत्र कृत्प्रत्ययः एव क्विन् वा कण् वा नास्ति एव। एतत् भाष्यारूढमेव। एतत् नूतनतया अस्माभिः आधुनिकैः उच्यमानमिति नास्ति। एतत् भाष्यारूढमेव। भाष्ये तत्सम्बन्धि वार्तिकमपि दृश्यते इति कृत्वा तर्हि इदं वार्तिकं पूर्वतनैः काशिकाकर्तृभिः न दृष्टं वा? तैरपि दृष्टमेव, परन्तु तैः इदं वार्तिकं पूर्वपक्षवार्तिकमिति मत्वा त्यक्तं स्यात्। तदेव कारणम्। इदं वार्तिकं वयमेव इदानीन्तनकाले भाष्यं किञ्चित् पठामः खलु। ते काशिकाकर्तारः वा पतञ्जलिकर्तारः वा तत् वार्तिकं नैव पठन्ति वा? अवश्यं ते पठन्ति, परन्तु तैः किं चिन्तितं स्यात्, इदं पूर्वपक्षवार्तिकमिति कृत्वा अस्य अपेक्षा ग्रन्थनिरूपणावसरे नापेक्षितमिति मत्वा त्यक्तं स्यात्। एवं तत्त्वबोधिन्यां स्पृष्टं, पतञ्जल्यां न्यासे च न स्पृष्टं। वस्तुतः सर्वापि पतञ्जलिः मया न दृष्टा, सर्वः अपि न्यासः अपि मया न दृष्टः। सर्वस्य सूत्रस्य अयं स्वभावः। एकस्य विचारः अन्यत्र भवति, अन्यस्य विचारः अत्र भवति। अत्र नास्ति इति वक्तुं वयं न प्रभवामः। आधुनिकया तद् द्रष्टव्यम्, इतोपि चिन्तनीयम्। एतैः काशिकादिकं कृतम् इत्युक्ते भाष्यादिकम् अदृष्ट्वा कृतम् इति तु कथनम् अत्यन्तं साहसं हास्यास्पदं च। सर्वं भाष्यादिकं पठितं, परन्तु तस्य विचारः अन्यत्र कृतः प्रायः, अथवा अत्र अनपेक्षितमिति मत्वा तस्य स्पर्शः न कृतः। इदानीं शब्दकौस्तुभलक्ष्यं वा अथवा प्रबृहमनोरमा लक्ष्यं वा बृहच्छब्देन्दुशेखरलक्ष्यं वा इदं नास्ति। लक्ष्यभेदेन ग्रन्थस्वरूपभेदः। काशिका इत्युक्ते लक्ष्यमन्यत्। काशिका इत्युक्ते अष्टाध्याय्याः सामान्यं विवरणं काशिका, तावदेव। इदानीम् अष्टाध्याय्याः सामान्यं विवरणम् इत्युक्ते तत्र एवं गभीरं कृत्वा विचारे तर्हि तस्मिन् ग्रन्थे कोऽपि न प्रवर्तते। कः प्रवर्तते? एतद् ग्रन्थपठनापेक्षया भाष्यपठनमेव वरमिति मन्यते। भाष्यस्थाः विचाराः सर्वेपि अत्र कृताः इत्युक्ते एतत् पठनं किमर्थं भाष्यमेव पठ्यताम् इति मत्वा अस्य ग्रन्थस्य आदरः न स्यात् इति मत्वा सामान्यस्तरे यदपेक्षितं यावदपेक्षितं तदेव काशिकायाम् उक्तम्। तस्य व्याख्यानभूतन्यासकरणयोपि काशिकां प्रामाण्यत्वेन मत्वा तथा विचार्यते। कौमुद्याश्च लक्ष्यमन्यत्। एवञ्च लक्ष्यभेदं स्वीकृत्य ग्रन्थभेदः तदाधारेण विवरणभेदः। शब्दकौस्तुभस्य लक्ष्यम् अन्यदेव। शब्दकौस्तुभस्य लक्ष्यं केवलं सूत्रार्थविवरणं नास्ति। कौस्तुभः इत्युक्ते
मणिः मणिः इत्यर्थः शब्दकौस्तुभः इत्युक्ते मणिः कीदृशः तस्य मणेः प्रकाशते शुद्धं मणेः मणेः कश्चन धर्मः शुद्धत्वं तत्र शुद्धता वर्तते इदानीम् अत्र शुद्धतार्थं विचारः अतः एतेषाम् इदम् अपेक्षितम् इदं न लिख्यते तर्हि इदं किञ्चित् सम्यक् कृतं न भवति शब्देन्दुशेखरः इत्यस्य अर्थः शब्द एव इन्दुशेखरः नाम शिरोभूषणं कस्य शिरोभूषणं परमेश्वरस्य शिवस्य शिरोभूषणं किं शिवस्य शिरोभूषणम् इत्युक्ते शब्दः शिरोभूषणम् इति तत्र स्वीकृतं शब्दः एव शिवः इत्यपि पक्षः अस्ति परन्तु शब्देन्दुशेखरः इत्यत्र शब्दः एव शिरोभूषणम् इति स्वीकृतं शिवस्य इति मत्वा तथा ग्रन्थनामकरणं कृतं शिवस्य शब्दस्य इन्दोश्च अभेदसम्बन्धः शब्दरूपः यः इन्दुः तादृश इन्दुरेव भूषणं यस्य सः शब्देन्दुशेखरः शब्दः इन्दुः नाम इन्दुः चन्द्रः यथा कोमलः मृदुस्पर्शी शीतलस्पर्शी च तादृशः शब्दः एव शिरोभूषणम् एवंविधशब्दः शिवस्य भूषणत्वेन भवितुमर्हति इदानीं शिवस्य भूषणत्वेन भवेत् इत्युक्ते अयं शब्दः कीदृशः स्यात् अत्यन्तं शुद्धः स्यात् पुनः इन्दौ कालं किमस्ति इत्युच्यते तदन्यत् इन्दौ तदेव परन्तु शिरोभूषणं शिवस्य चन्द्रकला एव भवति सम्पूर्ण पूर्णिमाचन्द्रः चन्द्रः नास्ति तैः तथा नाम कृतं नाम एवंविध शुद्ध किमर्थम् उक्तम् इत्युक्ते शिवः नाम चन्द्रेण काञ्चित् कलां स्वीकृतवान् इति कृत्वा सा कला सर्वदा स्थिरा भवति तत्र लोपः न भवति अन्याः पञ्चदश कलाः लिप्यमानाः अथवा वर्तमानाः भवन्ति परन्तु इयं चन्द्रकला तावत् सर्वदा स्थिरा भवति तत्र लोपः वा नाम नूतनतया तस्य उत्पत्तिः वा किमपि न भवति चन्द्रकला सर्वदा चन्द्रकला एव तत्र नूतनत्वेन कश्चन प्रारूपः वा अन्यतरस्य नाशः इति किमपि नास्ति एवं करोति तथा तादृशः शुद्ध शब्दः शिवस्य शिरोभूषणं भवतु इति मत्वा अयं शब्दः आरब्धः शब्देन्दुशेखरः तादृशशब्दः अवश्यं शुद्धः भवेत् लक्षणभिन्नं इति कृत्वा विचारविषयभेदः अग्रिमकाले किमपि शब्देन्दुशेखरस्य लघुशब्देन्दुशेखरः बृहत्शब्देन्दुशेखरः उभयः इदं सर्वमपि एतदेव कृतं इदानीं वयं साधयामः 4 hours 4 days अस्मिन् पक्षे कन् प्रत्यये कृत्पक्षे अयं प्रत्ययः कृत्वं प्रत्ययः इत्युक्ते एवम् अन्यथा एवम् ఏమైంది यतः मया पठनपाठनमेव इमे विचाराः पाठ्यन्ते इमे विचाराः कदा पाठिताः इत्युक्ते एवं नाम अधीतमपि
కేవలం ఆవట్టి అంటే అవగాహన అవబోధన తర్వాత అన్నిదే वस्तुतः अत्र अस्माकं चिन्तने मया यत् उक्तं तत्र सर्वस्यापि केवलं वेदेव प्रमाणं सत्यस्य सत्यम् अन्यः प्रमाणं नास्ति परन्तु अत्र ग्रन्थान् आश्रित्य एवमेव किञ्चित् अवगन्तुं शक्नुमः इत्यस्ति इतोपि बहुवारं पठनेन इतोपि अस्माकं पठनेन एकवारं पठनेन बहुवारं पठनीयम् अस्तु दक्षिणहस्तस्य पठितुं शक्यते अन्यथा पడుకుందా లే పెద్ద పడి కింద ఇప్పుడు తినేస్తున్నాను మార్నింగ్ నైట్ పెడతాను మార్నింగ్ ఆన్ చేసుకుని 4 రోజులు అమ్మ తీసుకోలేదు ఏమైనా వందించే 2 రోజులు అయ్యి యూజెస్ మాట్లాడితే ఇద్దరు మూవీగా నిద్రపోతుంటే రోజు ఆ పాట కరెక్ట్గా మనం మాట్లాడేటప్పుడే ఆవిడ గోడ మూవీ ఎడైనా అదే వెళ్ళిపోమన్నాడు తర్వాత నెగోషియేషన్ కలిసి అవ్వ నీకు నేను 4 తీస్తాను మా నాన్న డబ్బులు తీసుకోలేదు ముందు అంటే 450 తీసుకున్నాను అప్పుడు అమ్మే ఎంత తీసుకున్నప్పుడు దగ్గర నుంచి 400 కదా 450 అదే 450 తీసుకున్నాను 450 తీసుకుంటున్నాడు నాకే పెట్టేస్తారండి నెక్స్ట్ చెప్పాడు మార్చింగ్ రాత్రి గ్రీన్ ఓన్లీ రాత్రి గ్రీన్ వన్ చేసుకోవాలి 4 రోజులు తీసుకున్నాను ఇది రాత్రి 4 రోజులు తీసుకుంటే ఇస్తాడు